क्रमण सङ्क्रमण संस्कृत వందే సంస్కృతమాతరం సర్వే సుప్రభాతం స్వస్తి శ్రీ శార్వరి పుష్య స్వస్తిశ్రీ శావరి పుష్యబుళతృతీయా ఆదివాసరూకొత్తర దిస్రవర్షస్ జనవరి ఏకత్రింశత్ వార్తాసు భవతాం సర్వేషాం హార్ద స్వాగతం ఇయం సంస్కృత భారతి తెలంగాణ సంప్రతి వార్తయంతాం ప్రవాచికా శ్రీమతి నిట్టల వార్తా వార్తపాదక

కరోనా వ్యాప్తే నియంత్రణార్థం లక్నో మెట్రో శాఖాయా అధికారి మెట్రో రైల్యనపేటకాతినితకి అర్థ్రావలెట్ కిరణ స్వచ్ఛం కారయంతి ఎదృశ స్వచ్ఛత్యం ప్రపంచే కవలం అమెరికాయా న్యూయార్క్ నగర మెట్రో విభాగం స్మ అధునా భారతో మెట్రో విభాగ अस्मिन् विषये प्रपञ्चे एव द्वितीयस्थाने अस्ति इति भारतस्य राजधान्यां नूतनकृषकप्रपत्रकविरोधविषये प्रायः मासद्वयात् आन्दोलनानि प्रचलन्ति एतावत्पर्यन्तं केन्द्रसर्वकारः कृषकसङ्घाः इत्यनयोः द्वयोः मध्ये दशाधिकवारं चर्चाः सञ्जाताः तथापि कृषकाः सन्तृप्ताः न अभवन् अस्मिन् सन्दर्भे भारतप्रधानमन्त्री श्रीमान् नरेन्द्रमोदीमहोदयः नूतन अर्थसङ्कल्पे कृषकेभ्यः वराणि प्राकटिष्यामः इति ह्यः अखिलपक्षसमावेशे विपक्षान् समसूचयत् देहल्यां परह्यः शुक्रवासरस्य सायङ्काले सञ्जातस्य विस्फोटनस्य कारकाः वयमेव इति जैश् उल् हिन्द आतङ्कवादसंस्था प्राकटयत् इति जैश् टेलिग्राम् वाहिन्यां समाचारः आगतः तथैव ह्यः देहली आरक्षणाधिकारिणः विस्फोटनविषये प्रमुखसमावेशं समचालयन् भारते विद्यमानेभ्यः पञ्चवर्षन्यूनबालेभ्यः सर्वराज्येषु अद्यारभ्य पल्स् पोलियो बिन्दुप्रदानकार्यक्रमः प्रचलति अस्मिन् सन्दर्भे तेलङ्गाणायां अद्यारभ्य फ़िब्रवरि द्वितीयदिनाङ्कपर्यन्तं भाग्यनगरे फिब्रवरी, द्वितीय फिब्रवरी च प्रचलति एतदर्थं तेलङ्गाणासर्वकारः प्रायः अष्टात्रिंशत् लक्षाधिकबालेभ्यः पल्स् पोलियो बिन्दुप्रदानं कर्तुं संसिद्धः अभवत् आन्ध्रप्रदेशे पञ्चायतीनिर्वाचनानां सञ्चालनाय निर्वाचनसञ्चालनसमितिः फ़िब्रवरि मासस्य नवम त्रयोदश सप्तदश एकविंशति इत्यादीनां दिनाङ्कानां चयनम् अकरोत् एतेन कारणेन एषु दिनाङ्केषु ए पी सर्वकारः सर्वविधविभागानां स्थानीयविरामान् प्राकटयत् तेलङ्गाणायां प्रत्येकस्मै गृहाय अन्तर्जालं प्रदातुं फैबर् ग्रिड् परियोजनामेकां प्रारभ्य अनतिकाले एव समाप्य सर्वप्रजाभ्यः अन्तर्जालस्य विनियोगाय अवकाशं परिकल्पयिष्यामः इति च तेलङ्गाणायाः ऐ टी मन्त्री श्रीमान् के टी आर् महोदयः ह्यः समसूचयत् अद्यतनं सुभाषितं मातरं पितरं पुत्रं दारान् अतिथिसोदरान् हित्वा गृहीणभुञ्जीत प्राणैः कण्ठगतैरपि भावः गृहस्थः स्वगृहे मातरं पितरं पुत्रं पत्नीम् अतिथिं सोदरान् च त्यक्त्वा एकः एव भोजनं कदापि न कुर्यात् धन्यवादाः संस्कृतेन सम्भाषणं कुरु संस्कृतेः संरक्षणं कुरु